संसमित्यो वसे वृषन्नग्ने विश्वान्यर्यः इलस्पदे समिध्यसे स नो वसून्याभार सङ्गच्छध्वं संवादध्वं संवोमनांसि जानताम् देवा भागैयथा पूर्वे संजानाना उपासाते समानो मन्त्रः समीतिः समानी समानं मनः सह चित्तमेषाम् समानं मन्त्रमभिमन्त्र एव समानेन वो हविषा जुहोमि समानी वागूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वस्सुषः सति तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपादये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दीगातु भेषजं शन्नो अस्तु द्विपदेशं चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ संसमित्यो वसे ॐ शान्ति शान्ति शान्तिः ॐ